सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन्नमस्ते। ದಶಕ 35 35 ಶ್ರೀರಾಮಚರಿತವರ್ಣನಂ. नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथ युगपत् पत्रिणा सप्तसालान्। हत्वा सुग्रीवघातोद्यतमतुलबलं वालिनं व्याजवृत्त्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते। सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणाया वनं राम्। सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रियास प्रयासैः। त्वद्वार्ता कर्णनोद्य गरुदुरुजव सम्पाति सम्पाति वाक्या प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम्। प्रक्षुद्योद्यानमक्ष क्षपणचरणरणः सोढबन्धो दशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते। त्वं सुग्रीवाङ्गदादि प्रबलकपिचमू चक्रविक्रान्तभूमि चक्रोऽभिक्रम्य पारे जलधि निशिचरेन्द्रानुजा श्रीयमाणः। तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोष प्रास्ताग्नेयास्त्रतेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम्। कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्य यातो यातून्यामर्द्यदंष्ट्रा नखशिखरिशिला सालशस्त्रैः स्वसैन्यैः। व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्ध पतगपतिगरुन्मारुतैर्मोचितो भूः। सौमित्रिस्त्वत्र शक्ति प्रहृतिगलदसुर्वातजानीतशैल घ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम्। मायाक्षोभेषु वैभीषणवचनहृत स्तम्भन कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलमखिलचमो भक्षिणं व्यक्षिणोस्त्वम्। गृह्णन् जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निषु धां प्रगृह्णन्। देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्वृक्षसङ्घैः लङ्काभर्त्रा च साकं निजनगरमगाः सप्रियः पुष्पकेण। प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः। मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः। शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्थयः शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीता सुतौ ते। वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेर् आज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालार्थितो भूः। हेतो सौमित्रिघाती स्वयमथ सरयोमग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम्। सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या। नो चेत् स्वात्मानुभूतेः क्व नु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान्। नारायण अखिलगुरो भगवन्नमस्ते।